ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षोडशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् तत्र अस्माभिः कृभ्वस्तियोगे सम्पद्यकर्तृच्विः इति सूत्रे उदाहरणानां नाम अस्य सूत्रस्य उदाहरणानां सिद्धिः कृता। तत्रैव अस्य च्वौ इति यत् सूत्रं तस्य तत् सूत्रमपि अस्माभिः तत्र पठितम्। यद्यपि अस्य च्वौ इति विगतपाठे एव अस्माभिः पठितं वर्तते, परन्तु तत्र गतपाठे एतत् सूत्रद्वयस्य उदाहरणं तत्र दृष्टं। तत्र कृष्णीकरोति इति उदाहरणं दृष्टम्। अकृष्णः कृष्णः सम्पद्यते तं करोति कृष्णीकरोति इत्येवं रीत्या। एवं किल ततः तत्रैव ब्रह्मी भवति, अब्रह्म ब्रह्म सम्पद्यते ब्रह्मी भवति, गङ्गी स्यात् नाम क्रमशः क्री भू अस् इति धातुत्रयस्य योगे त्रीणि इमानि तत्र रूपाणि अस्माभिः दृष्टानि। तदनन्तरं तत्र वार्तिकं दृष्टम् अव्ययस्य च्वावीत्वन्नेति वाच्यम् इति। नाम अव्ययं यदि किमपि वर्तते अकारान्तम् आकारान्तं वा तस्मात् च्वि प्रत्ययः परतः भवति यदि, तर्हि तस्य ईत्वं न भवति इति तत्र उच्यते। तत्र दोषाभूतम् अहः दिवाभूता रात्रिः इति तत्र अस्माभिः रूपं निर्मितम्। अयं विषयः अव्ययीभावश्चेति सूत्रे भाष्ये उक्तः भवति इति मूले एव अस्माकं कृते उक्तम्। ततः क्यच्योश्च इति सूत्रम् अस्माभिः पठितं। हलः परस्य आपत्ययकारस्य लोपः स्यात् क्ये च्वौ च परतः इति तस्य अर्थः दृष्टः अस्माभिः। गार्गी भवति इति रूपं साधितं। तदनन्तरं च्वौ च इति सूत्रं पठितं। च्वौ परे पूर्वस्य दीर्घः स्यात् इति तस्य अर्थः दृष्टः। शुचि भवति पटु स्यात् इति रूपद्वयं पठितम्। अत्र अव्ययस्य दीर्घत्वं न इति केचन कथयन्ति, तन्निर्मूलं नाम तत्र बीजं किमपि नास्ति। स्वस्ति स्यात् इति प्रयोगः यः दृश्यते सः तु महाविभाषया च्वेः अभावात् सिद्धः भवति सः प्रयोगः अथवा तद्रूपं। ततः स्वस्ति स्यात् इत्यपि पक्षे स्यादिति चेत् अस्तु, नाम तर्हि तु तत्र दीर्घः भवतु। यदि नेष्यते तर्हि अनविधानात् च्विः एव नोपपद्यते इति अस्तु। नाम तत्र उभयविधरीत्या विचारं कृतवान्। नाम शिष्टप्रयोगाः यदि सन्ति तर्हि साधयन्तु, साधयितुमुपायाः वर्तन्ते। यदि न सन्ति तर्हि तु न सिद्ध्यति इत्येव। तर्हि च्विप्रत्ययस्य उत्पत्तिरेव तत्र न कर्तव्या तावदेव। ततः अमातरं मातरं करोति इत्यस्मिन् अर्थे रीङ् इति पठितं सूत्रं स्मारितवान्। ऋकारान्तस्य शब्दस्य स्थाने रीङ् इति आदेशः भवति। अर्थात् मातृ इति शब्दे यः अन्ते ऋवर्णः तस्य री इति आदेशः भवति। अतः तत्र मात्री करोति इति रूपं तदपि सिद्धं भवति। तदनन्तरम् अस्माभिः
अरुर्मनुश्चक्षुश्चेतो रहोरोजसान् लोपश्च इति सूत्रं पठितुम् आरब्धम्। अस्य सूत्रस्य तत्र अर्थः दृष्टः अस्माभिः। तत्र नाम सम्पद्यकर्तरि अर्थे अरुष मनस चक्षुष चेतस् रहस् रजस् एतेषां शब्दानां लोपः भवति, अर्थात् अन्त्यस्य एव अलः लोपः भवति। अपि च एतेभ्यः शब्देभ्यः च्विप् प्रत्ययोऽपि भवति। यदि कृभ्वस्ति योगः भवति, कृ भू अस् एतैः धातुभिः यदि योगः तत्र भवति तर्हि एवं खलु इति अस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः च इत्थं लक्षिताः। तत्र मातृशब्दात् च्विप्रत्यये विशेषमाः रीङ्कृत इति अरुर्मनुश्चक्षुः येषाम् इति मूले उक्तं खलु, येषां लोपः स्यात् च्युश्च अरुस् मनस् चक्षुस् चेतस् रहस् रजस् इत्येतेषाम् इत्यर्थः। एवं खलु, एतेषां लोपः अपि भवति च्युप्रत्ययोऽपि भवति इति सूत्रार्थः विस्तरेण ज्ञात एव इति एतावान् भागः गतपाठे अस्माभिः अस्य स्वार्थिकप्रकरणस्य कश्चन पठितः। अयं षोडशः पाठः अस्य स्वार्थिकप्रकरणस्य प्रवृत्तः। अधुना अग्रे सप्तदशः पाठः अस्माकं क्रमे तद्धितेषु स्वार्थिकप्रकरणस्य अस्य भवति तत्र आरब्धः। किं कथयति अग्रे व्याख्याता तद्द्रष्टव्यम्। अस्य यानि उदाहरणानि सम्भवन्ति तानि अपि च साधनीयानि। कथयति पूर्वेण एव प्रत्ययसिद्धेः तत्संनियोगेन अन्त्यलोपः इति विधीयते। नाम प्रत्ययस्य या सिद्धिः वर्तते, एवं खलु, च्विप् प्रत्ययः यः वर्तते तस्य या सिद्धिः भवति तत्तु प्राक्तनसूत्रेण एव अत्र सिद्ध्यति। एवं किल प्रकृते तु अन्त्यलोपः एव एतेन सूत्रेण विधीयते इति उच्यमानं वर्तते। सम्यक्। ततः उदाह्रियते अरू करोति इति प्रथमम् उदाहरणं। क्रमशः अत्र अरुस् तत्र अरुष् मनस् चक्षुष चेतस् रहस् रजस् षट् शब्दाः पठिताः वर्तन्ते। अतः षड् उदाहरणानि अत्र अस्माभिः पठनीयानि सन्ति। अरू करोति, अरू नाम व्रणविशेषः जायते खलु शरीरे, सः कथयति अनरुः अरुः सम्पद्यते तत्करोति इत्यर्थः। नाम व्रणः यः नास्ति सः व्रणः सम्पद्यते तत्करोति इति अर्थः अरू करोति इत्यस्य भवति। कथयति प्रकृतेरन्त्यलोपे, अलोन्त्यपरिभाषया अन्त्यस्य एव तत्र लोपः भवति। एवं खलु। उकारस्य चौच इति दीर्घः, च्विप्रत्ययः अपि भवति। रेफस्य अरुष् इत्यत्र अन्त्यः यः षकारः तस्य लोपः भवति। अरु च्वि करोति इत्यस्य इत्यनेन क्रियापदेन अथवा कृधातुना योगः अस्त्येव। अतः अरू करोति इति तत्र रूपं सिद्धं भवति। एवं किल।
उन्मनीकरोति। मनस् अपरः शब्दः मनस् इति अस्ति खलु, तद् उद् उपसर्गपूर्वकत्वात् स्वीकृतः वर्तते मनस् इति। तर्हि रूपम् साधनीयमस्ति। उन्मनीकरोति इति अस्ति वा न? तत्र उन्मनी स्यात् इति अस्ति। गतपृष्ठे अस्ति मम पुस्तके उन्मनी स्यात्, परन्तु व्याख्याता लिखति उन्मनीकरोति। तर्हि पाठभेदः स्यात् वा अस्य सविधे इति मम भाति। यतोहि मूले उन्मनी स्यात्, प्रयोगः तु उभयथापि शक्यते, क्लेशो नास्ति। अस्धातोः अपि अनुप्रयोगो भवितुमर्हति, कृ अपि च भू इत्यनयोः अपि प्रयोगः भवितुम् अर्हति। एवं खलु व्याख्यातारं पश्यामश्चेत् इत्थं भाति यत् तस्य पुरतः मूले उन्मनीकरोति इति पाठः अस्ति वा इति। कथयति उन्मनाः सम्पद्यते तं करोति इत्यर्थः। अनुन्मनाः यः वर्तते सः उन्मनाः सम्पद्यते। एवं खलु औदासीन्ययुक्तः खिन्नः सन्, यः खिन्नः नास्ति सः खिन्नः सम्पद्यते, तं करोति उन्मनीकरोति इति। सम्यक् कथयति चौ अन्त्यलोपः, तदेव अत्रापि उन्मनस् इति शब्दः भवति खलु, तस्य अन्त्यस्य लोपः भवति। परतः नाम च्वि प्रत्ययः तस्य सर्वलोपः तु भवत्येव। उन्मन इत्यत्र अकारः अन्ते तत्र अवशिष्टः भवति, तस्य अस्य चौ इत्यनेन सूत्रेण ईत्वं भवति। अतः उन्मनीकरोति इति रूपं तत्र सिद्धं भवति। उक्तवान् ईत्वञ्च उक्तमेव। अपरः शब्दः कः अस्ति सूत्रे? आरुर्मनुश्चक्षुष् इति वर्तते। तत्रापि उदौपसर्गपूर्वकत्वात् औदाहरन् वर्तते। अपि च तत्र उन्मनी स्यात् इति अस्ति खलु मूले, तदपि रूपं सिद्ध्यत्येव अस्धातोः अनुप्रयोगे इत्यपि वयं जानीमः। इदानीम् उद् उपसर्गपूर्वकः यः चक्षुषि इति शब्दः वर्तते तद्विषये उदाह्रियते। किमस्ति उदाहरणम्? उच्चक्षूकरोति इति मूले पश्यन्तु। उच्चक्षूकरोति अर्थात् उपरि करोति स्वकीयं चक्षु इति, नाम अधः एव पश्यन् न भवति, अथवा अधः पश्यन् नासीत् अधुना उपरि पश्यन्नस्ति इति भावः। एवं खलु तत्र तदेव विग्रहः दत्तः कृतः वर्तते। अनुच्चक्षुः उच्चक्षुः सम्पद्यते तं करोति। चौ अन्त्यलोपो दीर्घश्च, नाम उच्चक्षुष् इति शब्दात् च्वि प्रत्ययः करोति इत्यस्य प्रयोगस्तु अस्ति एव, अनुप्रयोगः अथवा योगः तु अस्ति एव। अतः उच्चक्षुष् इत्यत्र यः षकारः वर्तते तस्य षकारस्य लोपः भवति। एवं खलु चक्षु इत्यस्य चौ च इत्यनेन दीर्घः भवति। एवं किल? यथा अरूकरोति इत्यत्र अत्र ईत्वं न प्रवर्तते, यतोहि अकारः अन्ते नास्ति, अन्त्यवर्णस्य लोपानन्तरं। यथा उन्मनी भवति अथवा उन्मनी करोति अथवा उन्मनी स्यात् इत्यत्र यथा आसीत् तथा। एवं खलु ततः अग्रे अरुर्मनुश्चक्षुश्चेतस् इति शब्दः वर्तते खलु अग्रे, तत्सम्बद्धम् उदाहरणं कथयति। उच्चैती करोति, मूले पश्यन्तु। उच्चैती करोति। एवं किल? कथं विग्रहः? अनुच्चेताः उच्चेताः सम्पद्यते। अनुच्चेताः इत्यत्र अनुच्चेतस् इति शब्दः भवति। चेत अन्तः शब्दः अयम्, अथवा चेतस् इत्यन्तः। चेतस् अन्ते वर्तते। मया सन्धिकार्यं चेतोऽन्तः इति वक्तव्यं, सन्धिकार्यं कृत्वा यदि सान्तस्य निर्देशं कर्तुम् इच्छेयं
चेतोऽन्तः अयं शब्दः। कः? अनुच्चेताः इति। अतः तत्र अनुच्चेताः उच्चेताः सम्पद्यते तं करोति इति विग्रहः तत्र उच्यते। चौ अन्त्यलोपः। एवं किल? तर्हि चेतस् सकारस्य लोपः भवति, ईत्वञ्च अकारः अन्ते लभ्यते, अतः चौ अस्य चौ इत्यनेन ईत्वं भवति। अतः उच्चेतीकरोति। कोऽर्थः? किम् अवगम्यते उच्चेतीकरोति इत्यनेन? एवं खलु? अर्थस्य स्पष्टता अपि अस्माकम् अपेक्षिता किल? तदेव अनुच्चेतः उच्चेतः सम्पद्यते नाम सः सचेताः सम्पद्यते, नाम जागरूकः भवति, नाम केवलं तत्र शरीरेण एव न भवति, चित्तेन अपि तिष्ठति, तस्य समग्रतया तत्र अवधानं भवति सर्वेषु विषयेषु इति। अग्रिमः शब्दः कः वर्तते सूत्रे? आम्, रहस्। अरुर्मनुश्चक्षुश्चेतो रहो, रहस् इति कथयति। रहः विजनप्रदेशः इति। यस्मिन् प्रदेशे जनानां वियोगः अथवा विगतत्वम् अस्ति, न सन्ति। विशिष्टं रहः विरहः। रहस् शब्दस्य अर्थः उक्तः एव। विजनः तत्र विजनप्रदेशः अर्थात् तदेव यत्र जनाः न सन्ति, जनैः विहीनः प्रदेशः विजनः प्रदेशः, सः उच्यते रहः इति। विशिष्टं रहः विरहः भवति। एवं खलु? पश्यन्तु, विरहः इति अत्र नपुंसक विरहस् इति शब्दः वर्तते अत्र। विरहः तत्र नपुंसकलिङ्गे अपि श्रूयते, पुल्लिङ्गे अपि भवेदेव, यतोहि अस्य प्रायशः प्रयोगः तत्र पुल्लिङ्गत्वेनापि दृश्यते। काव्येषु प्रभूतः प्रयोगः द्रष्टुं शक्यः। विच्छेदः तदेव घप्रत्ययान्तः, रह धातोः घप्रत्ययान्तोऽपि अयं साध्यते इति कोशेषु वर्तते। अस्तु, विशिष्टं रहः विरहः। अविरहः विरहः सम्पद्यते तत्करोति इत्यर्थः। अतः प्रकृते विरहीकरोति। तर्हि तदेव चौ अन्त्यलोपः केन? अरुर्मनुश्चक्षुश्चेतो रहोजसान् लोपश्च ईत्वञ्च, नाम हकारात् परतः यः अकारः लब्धः तस्य स्थाने ईकारः भवति। अतः विरहीकरोति इति रूपं तत्र सिद्धं भवति। एवं खलु? अग्रे रजस् इति अन्तिमः शब्दः वर्तते। विरजीकरोति इति अस्ति तत्र। अविरजाः विरजाः सम्पद्यते इति। विग्रहं कृत्वा अथवा विगतः रजः यस्मात्, एवमपि भवितुमर्हति। रजः नाम रक्तादिकं। तर्हि किमुच्यते? अविरजा विरजाः सम्पद्यते तं करोति। तर्हि अविरजस् इत्यस्मात् चिप्रत्ययः कृधातोः योगे सति तत्र अन्त्यलोपे, नाम तदेव अरुर्मनुश्चक्षुश्चेतो रहोजसान् लोपश्च इत्यनेन अन्त्यस्य लोपः क्रियते। अविरजा च्वी करोति, च्वी इत्यस्य सर्वलोपः भवति। अस्य चौ इत्यनेन इत्वम्, ईत्वम्, एवं खलु? च्विः लुप्तश्चेदपि प्रत्ययलक्षणत्वेन समाश्रयितुं शक्यते, अन्यथा च्वि प्रत्यये सत्येव अत्र अकारलोपः कर्तव्यः प्रत्ययलक्षणे यदि काचित् समस्या तर्हि। आं, तर्हि विरजीकरोति। अतः विरजस् तदेव विरज करोति।
अस्य चौ इत्यनेन ईत्वं विरजीकरोति इति रूपं सिद्धं भवति। इमानि रूपाणि अथवा उदाहरणानि अस्य सूत्रस्य तत्र भवन्ति, यानि च अस्माभिः अत्र पठितानि। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते एवं: विभाषा सातिकार्त्स्ने इति। एवं किल? विभाषा इति प्रथमं पदं भवति, प्रथमान्तमेव। साति, व्याख्याता कथयति साति इति लुप्तप्रथमाकं, नाम अत्रापि प्रथमाविभक्तिः एव वर्तते, परन्तु तस्याः लोपः जातः वर्तते। तत्र छन्दोवत् सूत्राणि भवन्ति इति न्यायेन, यथा छन्दसि विभक्तिलोपः दृश्यते तद्वदत्रापि इति भावः। एवं किल? अग्रे कथयति च्विविषय इति। एवं खलु? अर्थात् साक्षात् सूत्रार्थः उच्यमानः वर्तते, परन्तु अत्र सूत्रार्थाय किं किम् अत्र स्वीकर्तव्यम् इति चेत् तदेव प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः कृभ्वस्तियोगसम्पद्यकर्तृच्विः सम्पद्यकर्तरि इति, अपि च अभूततद्भावे अभूततद्भाव इति वक्तव्यं। यत्र यदि च्वेः प्रसङ्गः तर्हि तस्य वार्तिकस्यापि सम्बन्धः स्वतः एव उपस्थितः भवति इत्यपि न विस्मर्तव्यम्। ततः तृतीयं पदं सूत्रस्य मया नोक्तं किल, कार्त्स्नी। कृत्स्नस्य भावः कार्त्स्न्यं, तस्मिन् कार्त्स्नी इति तत्र अस्य पदच्छेदः द्रष्टव्यः। सम्यक्। तर्हि कथयति व्याख्याता च्विविषये इति, नाम अभूततद्भावे सम्पद्यकर्तृ कृभ्वस्थियोगे इत्यर्थः। मूले उक्तं खलु अस्य सूत्रार्थत्वेन च्विविषये सातिर्वा स्यात् साकल्ये, नाम च्वेः विषयः कः? अभूततद्भावः। अभूततद्भावार्थे च्विप्रत्ययः भवति। अतः तस्मिन्नेव अर्थे साति इति अयं प्रत्ययोऽपि तत्र भवति, साति। लक्ष्यम् अस्ति अस्माकम्, अस्माभिः तत्र प्रयोगः अग्रे साधनीयः वर्तते। अग्निसात् भवति, अग्निः भवति इति इत्यादीनि रूपाणि साधनीयानि वर्तन्ते। अतः च्विप्रत्यय नाम अभूततद्भावः इति यः अर्थः पठितः, तस्मिन् अर्थे केवलः अयं च्विप्रत्ययः एव भवति इति नास्ति, अयं साति प्रत्ययोऽपि भवति इति। सम्यक्। इदानीम् अग्निशात् क्षन्तव्यः, अग्निसात् इत्यादीनि रूपाणि अग्रे साधनीयानि वर्तन्ते। एवं खलु? तत्र षत्वस्य वारणार्थं षत्वनिषेधपरकं सूत्रम् अधुना अग्रे उच्यमानं वर्तते। तच्च सूत्रं भवति एवं: सात्पदाद्योः इत्यस्ति अग्रे। सूत्रे एकमेव पदं भवति, सात्पदाद्योः इत्येव। त्रैपादिकम् इदं सूत्रम्। अष्टमाध्यायस्य तृतीयपादस्य 11-शततमं सूत्रं वयम् एतं पश्यन्तः स्मः। तत्र सात् च पदादिश्च, सात्पदादि तयोः सात्पदाद्योः इत्येवं प्रकृते तत्र इतरेतरयोगद्वन्द्वः भवति समासः। एवं किल? ततः प्रकृते सहेसाडस्सः इत्यस्मात् सूत्रात्
सः इत्यनुवर्तते। अपदान्तस्य मूर्धन्यः इत्यस्मात् मूर्धन्यः इत्यनुवर्तते। नरपरसृपिसृजि स्पृशि स्पृहि सवनादीनाम् इत्यस्मात् सूत्रात् न इत्यनुवर्तते। व्याख्याता अपि एतत् सर्वं कथयिष्यति। पश्यन्तु किं कथयति। शेषपूर्णेन सूत्रं व्याचष्टे सस्य षत्वं न स्यादिति। सात्पदाद्योः नाम सात् इत्यस्य यः सकारः पदादौ च विद्यमानः यदि कोऽपि सकारः तर्हि तादृशस्य द्विविधस्य सकारस्य केनापि यदि षत्वं प्राप्तं भवति तत् षत्वं न भवति। तदेव अग्रे कथयति। सातेः अवयवस्य पदादेश्च सस्य सूत्रार्थं सरलीकृत्य कथयन्नस्ति। एवं किल सस्य षत्वं न स्यात् इति। तस्य षत्वं न भवति। कथयति नरपरसृपित्यतः न इति अपदान्तस्य मूर्धन्यः इत्यतः मूर्धन्यः इति च अनुवर्तते इति भावः। इत्यनयोः तत्र अनुवर्तनं भवति इति तदुक्तमेव अग्रे कथयति। नाम क्रमशः उदाहरणं ददाति। पदादेरुदाहरति नाम सातः नाम सातिप्रत्ययः यः सद्य एव पठितः अस्माभिः विभाषासातिकार्सने तस्य अपि उदाहरणं दास्यति। आदौ पदादेः उदाहरणं यच्छन्नस्ति। दधि सिञ्चति इत्यस्ति खलु। कथयति शिचिधातोः धात्वादेशः इति शस्य सः एवं खलु शिचधातुः भवति। तस्य शकारस्य सकारः भवति सिञ्चति इति क्रियापदं भवति तत्र। रौधादिकः अयं धातुः। एवं खलु। ततः रौधादिकः एव किल द्रष्टव्यं। न तर्हि तु सिञ्चति नकारः तर्हि तु स्फुटतया श्रूयेत अथवा नकारोत्तरवर्तिनः लोपस्य वा काचित् व्यवस्था स्यात्। तर्हि गणान्तरीयः स्याद्वा इति। तौदादिकः वर्तते शेमुजादिनाम् इत्यनेन तत्र नुमागमः भवति मध्ये। अतः सिञ्चति इत्यत्र नुमः श्रवणं भवति। अस्तु तर्हि तदेव दधि सिञ्चति। तर्हि प्रकृते यः सकारः लब्धः वर्तते सः आदेशभूतः वर्तते। नाम धात्वादेशः इत्यनेन षकारस्य सत्त्वकरणात् लब्धः वर्तते। एवं खलु। तदेव तस्य आदेशप्रत्यययोः इति षत्वे प्राप्ते अनेन निषेधः। तेन सूत्रेण षत्वं प्राप्तं भवति परन्तु एतेन निषेधः उच्यते। अतः दधिषिञ्चति इति न भवति दधिसिञ्चति इत्येव भवति। एवं किल। अग्रे उच्यते कृत्स्नं शस्त्रम् अग्निः सम्पद्यते। इदानीम् अग्निसात् नाम प्रकृते सात् प्रत्ययविषये अस्माभिः यद् आरब्धं तद्विषये अधुना उच्यमानं वर्तते। नाम अग्निसात् इति यः प्रयोगः साधनीयः तद्विषये कथयति। कृत्स्नं शस्त्रम् अग्निः सम्पद्यते अग्निसात् भवति इति। विभाषासाति कार्त्स्ने इति अर्थे अपि तत्र साति प्रत्ययः उक्तः खलु। नाम तद् च्वेः अर्थः भवति तत्र अभूततद्भावः अस्ति तत्रापि। समग्रमपि शस्त्रं यद् वर्तते तद् अग्नौ क्वापि पतितम् अतः इदानीम् अग्नित्वेनैव तत् दृश्यते। अग्निसात् जातः अग्निसात् जातं तत् शस्त्रम् नाम ज्वलितः भवति। कथयति अग्निसादित्यत्र प्रत्ययावयवसकारात् षत्वे प्राप्ते अनेन निषेधः। एवं खलु। यथा रामेषु इत्यादिषु प्रत्ययस्य अवयवभूतः सकारः यः भवति तस्य षत्वं विधीयते। तद्वत् प्रकृते अपि प्रत्ययावयवभूतः सात् इत्यस्य अयं सकारः तस्य सकारस्य षत्वं प्राप्तं भवति। केन
आदेशप्रत्यययोः, परन्तु तस्य निषेधः सात्पदाद्योः एतेन क्रियते इति भावः। अतः अग्निसात् भवति इत्येव भवति, न तु अग्निशात्। एवं खलु? तदेव कथयति अग्रे। च्विप्रत्यये च्वौ च इति दीर्घः, नाम च्विप्रत्ययः अपि एतेन भवति खलु, विभाषासातिकार्त्स्ने इत्यनेन च्विप्रत्ययः अभूत् तद्भावात्। अतः च्वौ च इत्यनेन दीर्घः भवति। अग्नि इत्यत्र यः इकारः, तस्य इकारस्य ई रूपेण श्रवणं तत्र भवति, नाम दीर्घत्वेन श्रवणं भवति। अतः अग्नि भवति इति सिद्ध्यति। एवं किल? अग्रे कथयति। महाविभाषया इति व्याख्याता इङ्गितं करोति। मूले उक्तं खलु महाविभाषया वाक्यमपि। नाम प्रकृते महाविभाषा का समर्थानां प्रथमाद्वा इत्यस्मात् वा इति या आगच्छति सा पक्षे वाक्यमपि भवति इति भावः। कथयति तदेव समर्थानाम् इत्यतः वाग्रहणानुवृत्तेरित्यर्थः, तदुक्तमेव। अग्रे कथयति महाविभाषया सिद्धे इह विभाषाग्रहणं तु अपवादेन मुक्ते पुनः औत्सर्गिकच्वेः समावेशार्थम् इति। एवं खलु? नाम प्रकृतिविभाषासातिकार्त्स्ने इत्युक्तं खलु। विकल्पः तु महाविभाषैव सिद्धः भवति, तथापि विभाषाग्रहणं कुतः? अपवादेन मुक्ते पुनरुत्सर्गो न प्रवर्तते इति खलु उच्यते। अतः प्रकृते उत्सर्गस्यापि प्रवृत्त्यर्थम् अपवादः कः? साति। उत्सर्गः कः? च्वी। उत्सर्गस्यापि प्रवृत्त्यर्थं प्रकृते च्विप्रत्ययः अपि भवतु, तदर्थं विभाषाग्रहणं कृतम्। अन्यथा विकल्पस्तु महाविभाषयैव सिद्धो भवति स्म। परन्तु मूले किमुक्तं? महाविभाषया वाक्यमपि भवति, नाम वाक्यमपि भवति। आम्, वाक्यमपि पक्षे भवति, नाम कृत्स्नं शस्त्रम् अग्निः सम्पद्यते इत्येवं रीत्या वाक्यमपि भवति इत्यपि सत्यं, परन्तु तदेव अपवादेन मुक्ते पुनः पुनरुत्सर्गो न प्रवर्तते इत्यस्याः इति निषेधस्य बाधनायापि प्रकृतिविभाषाग्रहणं भवति इत्यपि अस्माभिः बुद्धौ स्थापनीयम्। समीचीनम्। ततः अस्मिन् सूत्रे मूले उक्तं किं? प्रत्युदाहरणमस्ति मूले इतोपि। कार्त्स्ने किम्? एकदेशेन शुक्ली भवति पटः। एवं खलु? समग्रमपि तत्र अभूततद्भावत्वेन रूपान्तरं प्राप्नुवत् स्यात्। कश्चन पटः अस्ति, नाम किमपि एकं वस्त्रम् अस्ति, श्वेतवस्त्रम्। एवं खलु? अथवा कृष्णवस्त्रं वर्तते, एकदेशेन शुक्ली भवति पटः। तत्र समग्रोऽपि कृष्णः पटः, नाम कृष्णवर्णयुक्तः पटः सर्वोऽपि तत्र श्वेतः न जायमानः वर्तते, नाम कार्त्स्येन श्वेतः न जायमानः वर्तते, नाम समग्रतया श्वेतः न जायमानः वर्तते, परन्तु तस्य कश्चन एकः भागः एव श्वेतत्वं प्राप्नुवद् वर्तते। अतः तत्र कार्त्स्ने इत्युक्ते सति तु तत्र एकः एव देशः, नाम एकः एव भागः कस्यचित् पटस्य शुक्लः जायमानः वर्तते, पूर्णतया समग्रतया तत्र शुक्लता न जायमाना वर्तते। तत्र अयं सात् न, तत्र तु च्विप्रत्ययः एव, अतः शुक्ली भवति इत्येव, अन्यथा तदेव शुक्लसात् भवति इति किमपि अनिष्टं रूपं लभ्यते स्म, तत्तु अत्र न भवति। एतावान् विषयः
अस्मिन् सूत्रे भवति, अथवा एतयोः द्वयोः सूत्रयोः नाम एकं तु त्रिषत्वविधायकमेव, परन्तु विशेषेण विभाषासाधिकार्थने इत्यत्र भवति। अस्तु, इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रे सूत्रं वर्तते, तदेव विकल्पेन सातिप्रत्ययविधायकमेव भवति। अभिविधौ सम्पदा च इति। तत्र अभिविधौ इति सप्तम्यन्तं पदं भवति। अभिविधि इत्यस्य सप्तमी विभक्तेः एकवचनान्तं भवति। सम्पदा इति तृतीयान्तं पदं भवति। सम्पद् इति शब्दस्य तृतीया विभक्तेः एकवचनान्तं भवति। च इति औव्ययं भवति। एवं खलु। प्रकृते किं किम् अनुवर्तते इति चेत् तदेव अभूत तद्भावे कृभ्वस्ति योगे सम्पद्यकर्तरि एतानि पदानि वार्तिकात् सूत्रात् च अनुवर्तन्ते। विभाषासातिकार्थने इत्यस्मात् सूत्रात् साति इति अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्येते च अन्येपि अधिकाराः अत्र लभ्यन्ते। सम्यक्। व्याख्याता कथयति, चकारः कृभ्वस्ति समुच्चयार्थः, नाम अस्मिन् सूत्रे यः चकारः पठितः, कृभ्वस्ति एते लभ्येरन्नत्र इत्येतदर्थः। तदाह सम्पदा कृभ्वस्तिभिश्चेति मूले पश्यन्तु। सम्पदा कृभ्वस्तिभिश्च, अत्र एकः धातुः इतोपि लब्धः, सम्पद्। सम उपसर्गपूर्वक पद धातुः। तेन अपि च कृ भू अस्, मूले पश्यन्तु सूत्रार्थः कृभ्वस्तिभिश्च योगे, नाम एतैः चतुर्भिः धातुभिः तत्तद उदाहरणे यदा योगः कृतः भवति, सातिर्वा स्यात् व्याप्तौ, नाम सातिप्रत्ययः विकल्पेन भवति। अभिविधिः इत्यस्य अर्थं कथयति, व्याप्तौ, तदेव व्याख्याता अपि ज्ञापयन्नस्ति। अभिविधौ इत्यस्य विवरणं व्याप्तौ इति, अभिविधौ इति व्याप्त्यर्थे अत्र प्रयुक्तं वर्तते। अभिव्याप्तिः गम्यमाना यदि भवति तर्हि इतोपि स्फुटः अर्थः, उदाहरणं तस्य अर्थं च विज्ञाय गृहीतो भविष्यति। कथयति, सातिप्रत्ययाभावे कृभ्वस्ति योगे पूर्वेण च्विः, यतोहि विकल्पेन सातिप्रत्ययः खलु कृतः वर्तते। मूले उक्तं पक्षे कृभ्वस्ति योगे च्विः, नाम पक्षे कृभ्वस्ति योगे सति च्विप्रत्ययोपि भवति इति भावः। एवं खलु। अतः तद्विषये कथयन्नस्ति व्याख्याता, पक्ष इति अर्थात् सातिप्रत्ययाभावपक्षे, नाम यस्मिन् पक्षे सातिप्रत्ययो न भवति, कृभ्वस्ति योगे कृभु अस् एतेषां धातूनां योगे पूर्वेण च्विः, नाम प्राक्तनसूत्रेण एव च्विप्रत्ययः भवति। सम्पदायोगे तु सातेरभावे वाक्यमेव, नाम सम्पद्धातोः योगे यदि सातिप्रत्ययः नास्ति तत्र तु वाक्यमेव भवति, न तु च्विः। कृभ्वस्ति योगे एव तद्विधानादित्यर्थः। च्विप्रत्ययस्तु कृभ्वस्ति योगे एव सम्भवति, नान्यथा। सम्पद्धातुश्चेत् तर्हि तत्र सातिप्रत्यय एव भविष्यति। एवं खलु। गतसूत्रे परन्तु तथा नासीत्, एवं किल। विभाषासाधिकार्थने तत्र अग्निसात् भवति भूधातोः अपि अनुप्रयोगः अस्माभिः दृष्टः। अत्र अयं विशेषेण सिद्धान्तः उच्यमानः वर्तते। एवं किल। अग्रे तत्र कथयति, सम्पदा योगे उदाहरति, नाम सम्पद् इति धातुना योगे उदाहरणं प्रस्तौति। किम्? अग्निसात् सम्पद्यत इति। मूले पश्यन्तु, अग्निसात् सम्पद्यते। अपि च अयं विषयः मूलेपि उक्तः खलु, सिद्धान्तः कः? सम्पदा तु वाक्यमेव, नाम सम्पदा
योगे अथवा सम्पद् इति धातुना योगे सति तु तत्र सात् प्रत्यय एव भवति इति। नैव, तत्र तु वाक्यमेव भवति इति, नाम यस्मिन् पक्षे सात् न भवति तस्मिन् पक्षे सात् तु भवत्येव। उदाह्रियते अग्निसात् सम्पद्यते, एवं किल। तत्र तदेव अग्निसात् सम्पद्यते, अग्निसात् भवति, शस्त्रम् अग्निः भवति इति रूपत्रयं दत्तं खलु मूले, क्रमशः साधने। तर्हि तदेव अग्निसात् सम्पद्यते, शस्त्रम् अग्निः सम्पद्यते अथवा किमपि अग्निः सम्पद्यते, अभूततद्भावार्थोऽपि अत्र वर्तते खलु। तर्हि प्रकृते अनग्निः अग्निः सम्पद्यते, एवं खलु। अग्निसात् सम्पद्यते इति इत्येवमेव विग्रहः कर्तव्यः किल। अथवा सम्पद्यते नाम अग्निः सम्पद्यते, अग्निसात् सम्पद्यते, अर्थः कः उक्तः? सम्पदा कृभ्वस्तिभिश्च योगे सातिर्वा स्यात् व्याप्तौ। ओह्, व्याप्त्यर्थः वर्तते, सत्यं सत्यम्, एवम् एवं व्याप्त्यर्थः अत्र भवति। तर्हि अग्निसात् सम्पद्यते, अत्र तदेव नाम अभूततद्भावः सम्बध्यते इति तु द्रष्टव्यम्। यतोहि प्रकृते अर्थनिर्देशः कृतः अभूत् किल। कः? तदेव अभिविधौ नाम अभिविध्यर्थे इति, एवं खलु। अतः अग्निशब्दात् अत्र तदेव साति प्रत्ययः विकल्पेन, अतः साति प्रत्ययः यस्मिन् पक्षे भवति तत्र अग्निसात् इति प्रयोगः साधनीयः। अग्रे कथयति, कृभ्वस्ति योगे उदाहरति, अग्निसात् भवति शस्त्रं, मूले उक्तं खलु अग्निसात् भवति शस्त्रम् इति। कथयति, अग्निसात् करोति अग्निसात् स्यात् इत्यपि उदाहार्यम्, एवं खलु। अग्निसात् भवति शस्त्रम्, अत्रापि अभिविध्यर्थः एव वर्तते, एवं खलु। अग्नेः तत्र अभिव्याप्तिः जायते, व्याप्तिः जायते, अभिविधित्वं भवति इति भावः इत्यर्थः। अतः तदेव अग्निसात् इत्यपि नाम अग्निसात् स्यात् नाम नैव व्याख्याता अग्निसात् करोति, अर्थात् कृधातोः कृधातुना योगे अग्निसात् स्यात् अस्धातुना योगे सत्यपि उदाहरणमत्र अवगन्तव्यं द्रष्टव्यम् इति भावः। एवं खलु। कथयति, कार्त्स्न्याभिविध्योः विशेषमाः, अर्थं कथयन् अस्ति अग्रे, परन्तु तदग्रे वक्ष्यते। परन्तु ततः पूर्वं जलसात् सम्पद्यते, जली भवति लवणम्, अन्यदपि उदाहरणं दत्तं वर्तते। लवणं यद् वर्तते तत् सर्वं जलसात् भवति, नाम जलमयं भवति, यथा समुद्रे लवणीयं जलं भवति, तस्मात् जलांशः यदि निर्गतः भवति तर्हि तत्र तद् जलवदेव दृश्यते, किञ्चिदपि जिह्वया स्पृष्टं भवति यदि सर्वं लवणमयं जायते, एवं खलु। अतः प्रकृते अपि तत्र नाम कार्त्स्न्यार्थः अवगन्तव्यः। जलसात् सम्पद्यते, जली भवति लवणं, नाम इदं लवणं यद् वर्तते तत् सर्वं पूर्णतया जली भवति अथवा जलायते, जलवत् परिवृत्तं भवति इति भावः। इदानीम् अभिविधिः इति यः अर्थः वर्तते, किञ्च कार्त्स्न्यम् इति च यः अर्थः वर्तते, तयोः भेदः कः इति कथयति अग्रे। ततः
उदाहरणेषु नाम तत्र विभाषासातिकार्सने इत्यत्र यानि उदाहरणानि रचितानि अथवा दृष्टानि अभिधौ सम्पदा च इत्यत्र च यानि उदाहरणानि दृष्टानि तेषु उदाहरणेषु कः सूक्ष्मः अर्थभेदः इत्यपि स्पष्टता भविष्यति। कथयति कार्त्स्न्याभिविध्योः विशेषमाः मूले पश्यन्तु तत्र आदौ इङ्गितं कृतवान् एकस्याः व्यक्तेरित्यादिना मूले पश्यन्तु एकस्याः व्यक्तेः सर्वावयव अवच्छेदेन अन्यथा भावः कार्त्स्न्यम्। सम्यक् नाम एका व्यक्तिः काचित् वर्तते आकृतिविशेषः एवं खलु तस्याः व्यक्तेः कथयति एकस्याः व्यक्तेः सर्वावयवच्छेदेन सर्वावयवावच्छेदेन अर्थात् सर्वैः अवयवैः सह इति भावः। अन्यथा भावः कार्त्स्न्यम्। अन्यथा भावः अन्यथा नाम अन्येन प्रकारेण तस्य परिवर्तनम् अथवा अन्येन प्रकारेण तस्य जायमानत्वं वा कार्त्स्न्यम् इत्युच्यते प्रकृते। अग्रे किमुक्तं बहूनां व्यक्तीनां किञ्चित् अवयवावच्छेदेन अन्यथात्वं तु अभिविधिः। मूले उक्तं खलु बह्व्यः व्यक्तयः यत्र वर्तन्ते तासां किञ्चित् अवयवावच्छेदेन कैश्चित् एव अवयवैः सह अन्यथा भावः नाम विकृतिः वा परिवर्तनं वा यः भवति सः अभिविधिः इत्युच्यते इति अयं भेदः कार्त्स्ने अभिविध्यर्थे च अत्र भवति। एवं खलु तर्हि एतद्लक्षणद्वयमादाय यानि उदाहरणानि अस्माभिः सम्पादितानि तत्र नाम तेषु लक्षणेषु सङ्गतिं विधाय अस्माभिः तत्र अर्थे कः सूक्ष्मभेदः वर्तते कार्त्स्ने अभिविधौ च इति अवगन्तुं शक्यम्। सम्यक् इति एतावान् कश्चन विशेषः अस्मिन् सूत्रे भवति। कस्मिन् सूत्रे अभिविधौ सम्पदा च इत्यत्र। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते इत्थं तदधीनवचने इति। प्रकृतसूत्रे तदधीनवचने इति एकमेव पदं भवति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। अत्र विग्रहः ज्ञेयः तस्य अधीनं तदधीनं षष्ठीतत्पुरुषसमासो भवति। तदधीनस्य वचनं तदधीनवचनं षष्ठीतत्पुरुष गर्भषष्ठीतत्पुरुषः वर्तते। षष्ठीतत्पुरुषस्यापि अन्तः एकः षष्ठीतत्पुरुषः वर्तते। समीचीनं। प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते अधिकाराः लभ्यन्ते। अभिविधौ सम्पदा च इत्यस्मात् सूत्रात् सम्पदा इत्यनुवर्तते। विभाषासातिकार्सने इत्यस्मात् साति इत्यनुवर्तते। कृभस्थियोगसम्पद्यकर्तृच्विः इत्यस्मात् कृभस्थियोगसम्पद्यकर्तृ इत्यनुवर्तते। वार्तिकात् अभूततद्भावे इत्यस्य तु अर्थः अत्र नाम सः अर्थः तु अत्र सम्बध्यते एव। अग्रे कथयति शेषपूर्णेन सूत्रं व्याचष्टे व्याख्याता कथयति सातिः स्यादित्यादिना मूले उक्तं खलु सातिः स्यात् कृभ्वस्तिभिः सम्पदा च योगे इति। ओह् अभूततद्भावे इत्यस्य अत्र नास्ति सम्बन्धः। तस्य सम्बन्धः नास्ति। कथयन्नस्ति अभूततद्भावे इति निवृत्तमिति भावः। आम् तदधीनवचने इति विशेष अर्थनिर्देशः खलु कृतः अतः तस्य सम्बन्धः अत्र नास्ति। मया यत् पूर्वमुक्तं तद् मम प्रमादः।
अस्तु, तर्हि सूत्रार्थः कः ज्ञातः? नाम सूत्रं योजनीयं केन, यः सूत्रार्थः उक्तः शेषपूर्णेन मूले तेन। एवं किल स्वामिविशेषवाचकं यत् प्रातिपदिकं भवति, तस्मात् तादृशात् प्रातिपदिकात्, एवं खलु, ईशितव्ये अभिधेये गम्यमाने कृभु अस् इति एतेभ्यः अपि च सम्पद् इति एतैः धातुभिः योगे सति सातिप्रत्ययो भवति स्वामिविशेषवाचकात् प्रातिपदिकात् इति अर्थः अस्य इतोपि सरलतया अवगन्तुं शक्यः। सम्यक् किमुदाह्रियते? राजसात् करोति, राजसात् सम्पद्यते, राजाधीनम् इत्यर्थः। कृभ्वस्ति योगे तदेव राजसात् करोति, एवं खलु। तदेव प्रकृते राजन् इति शब्दात् सात् प्रत्ययः यदि कृ सम्पत् इत्यनयोः इति आभ्यां तत्र योगः कृतः भवति, कृभु अस् सम्पत् इति एभिः धातुभिः तत्र योगः यदि भवति तर्हि सम्यक्। राजन् सात् करोति, न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति, राजसात् करोति, एवं खलु। नाम राज्ञः अधीनत्वेन करोति इति भावः। एवं सम्पद्धातोः योगे राजन् एतस्मात् सात् प्रत्ययः सम्पद्यते इति सम्पद्धातोः अपि तत्र योगः यदि भवति तर्हि अपि साति प्रत्ययः भवति। ततः अर्थं कथयन्नस्ति राजाधीनम् इत्यर्थः। नाम राजाधीनं करोति अथवा राजाधीनं सम्पद्यते इति तत्र अर्थः ज्ञेयः भवति इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे अत्र सूत्रमधुना पठामः। सूत्रं वर्तते एवं देयेत्राच इति। सूत्रे त्रीणि पदानि वर्तन्ते। देये इति एकं पदं वर्तते सप्तम्यन्तं, त्रा इति द्वितीयं पदं वर्तते लुप्तप्रथमागम्, च इति अव्ययपदं भवति, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तत्थिताः एते अत्र अनुवर्तन्ते तदधीनवचने इत्यस्मात् सूत्रात् इति सूत्रमेव अनुवर्तते। अभिधौ सम्पदा च अस्मात् सम्पदा इत्यनुवर्तते, विभाषा सातिकार्त्स्ने इत्यस्मात् सात् इत्यनुवर्तते, कृभ्वस्तियोगसम्पद्यकर्तृचिः इत्यस्मात् इति सूत्रं च्विवर्जम् अनुवर्तते। अभूततद्भावे इत्यस्यापि अत्र सम्बन्धः नास्ति। तदेव कथयन्नस्ति व्याख्यातः तदधीनवचने इत्यनुवर्तते। कृभ्वाद्योगे इति मूले देयेत्राच इत्यस्य अर्थं पश्यन्तु। तदधीने देये त्रा स्यात् सातिश्च कृभ्वादियोगे। तदधीनं यद्देयं भवति तादृशार्थविवक्षायां तदेव साति प्रत्ययः भवति कृभु अस् इत्यादीनां योगे सति। उदाहरिते विप्राधीनं देयं करोति। ततः पूर्वं व्याख्याता कथयति कृभ्वादियोगे इति, नाम कृभ्वस्तिभिः सम्पदा च योगे इति अर्थः। अत एव मूले तत्र कृभ्वादि आदिशब्दः अपि गृहीतः। कुतः? तत्र सम्पदपि अपेक्षितः इत्यर्थः। सम्पदिति धातुरपि अपेक्षितः इति भावः। समीचीनम्। आम्, तर्हि तदेव तत्र उदाह्रियते किल। विप्राधीनं देयं करोति, विप्रत्रा करोति। तर्हि विप्र इत्यस्मात् त्रा प्रत्ययः करोति, विप्रत्रा, एवं खलु। तर्हि विशिष्टः प्रयोगः, विशिष्टश्च प्रत्ययः एषः।
एवमेव सम्पद्धातोः योगे विप्रत्रा सम्पद्यते, एवमेव विप्रत्रा भवति, विप्रत्रा स्यात् इत्यादीनि अपि रूपाणि अत्र वक्तव्यानि। तदेव अग्रे कथने अस्ति, पक्षे विप्रसात् करोति, नाम यस्मिन् पक्षे अयन्त्रा न भवति, चकारग्रहणं खलु कृतं वर्तते, अतः साति प्रत्ययः अपि अत्र आगच्छति। पक्षे विप्रसात् करोति, देयार्थः गम्यमानः स्यात् इति तु अस्ति। देयार्थः यदि न स्यात् तर्हि न, तर्हि एषा व्यवस्था नास्ति। तत्र तदधीनं देयम् इति भवेत्, एवं खलु। दातुं योग्यं यद्वस्तु वर्तते तद् विप्रस्य अधीनत्वेन स्थापयति इति भावः, एवं किल। विप्रत्राधीनं देयं करोति, विप्रत्रा करोति, विप्रत्रा सम्पद्यते, पक्षे विप्रसात् करोति, प्रसात् करोति इत्यपि भवति। प्रत्युदाहरणं किं, देये किं राजसात् भवति राष्ट्रम्, एवं किल। अत्र देयार्थो नास्ति। राज्ञे राष्ट्रं न दद्मः खलु वयं, राष्ट्रं तु अस्माकमपि वर्तते, तदधीने स्यात् राष्ट्रं, परन्तु तस्मै न दद्मः वयं। नाम तस्मै राष्ट्रं देयं न भवति, यथा अन्यत् सामान्यं वस्तु भवति। अतः प्रकृते त्रा प्रत्ययो न भवति, साति तु भवितुमर्हति, यथा राजसात् राष्ट्रम् इत्युच्यते। सम्यक् इति अयं विशेषः अस्मिन् सूत्रे भवति। अधुना अग्रिमं सूत्रं वयं पठामः, तच्च एवं भवति। देवमनुष्यपुरुषपुरुमर्त्येभ्यो द्वितीया सप्तम्योर्बहुलम् इति। तत्र सूत्रस्य पदपरिचयः आदौ प्राप्तव्यः। तत्र देवमनुष्यपुरुषपुरुमर्त्येभ्यः इति एकं पदं वर्तते। अत्र पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। द्वितीया सप्तम्योः इति द्वितीयं पदं भवति। सम्यक्। षष्ठीविभक्तिः अत्र भवति, द्विवचनञ्च। बहुलम् इति प्रथमान्तं भवति, यस्य च अर्थं वयं जानीमः। क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः, क्वचिद् विभाषा, क्वचिदन्यदेव इत्यादिरर्थः प्रसिद्धः। सम्यक्। ततः अग्रे नाम अत्र विचारणीयमस्ति, विग्रहः विचारणीयः। व्याख्याता कथयति, पश्यन्तु, देवमनुष्यपुरुषपुरुमर्त्य इत्येतेभ्यः इत्यर्थः। अर्थात् तदेव इतरेतरयोगद्वन्द्वः वर्तते अत्र। देवश्च मनुष्यश्च पुरुषश्च पुरुश्च मर्त्यश्च, देवमनुष्यपुरुषपुरुमर्त्याः तेभ्यः, देवमनुष्यपुरुषपुरुमर्त्येभ्यः इत्येवं रीत्या बहुवचनत्वम् अत्र भवति। द्वितीया च सप्तमी च, द्वितीया सप्तम्यौ, तयोः द्वितीया सप्तम्योः। सम्यक्। प्रकृते देये त्रा च इत्यस्मात् सूत्रात् त्रा इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः, एते च अधिकाराः अत्र लभ्यन्ते। समीचीनम्। सूत्रार्थः द्रष्टव्यः। कथयति व्याख्याता, इत्येतेभ्यः इत्यर्थः। मूले सूत्रार्थः उक्तः खलु, एभ्यः द्वितीयान्तेभ्यः सप्तम्यन्तेभ्यः च त्रा स्यात्, नाम त्रा प्रत्ययो भवति इति भावः। अत्यन्तस्वार्थिकोऽयं, नाम अयं स्वार्थिकप्रत्ययः वर्तते, तावदेव, अन्यः कोऽपि अर्थः अत्र नास्ति। सात् इति कृभस्तियोगे इत्यपि निवृत्तं, तदपि अत्र न सम्बध्यते। कृभस्तियोग इत्यपि निवृत्तं, सात् इत्यपि निवृत्तम्, अभूत तद्भावादिकं तु सूत्रान्नास्ति एव। सम्यक्।
इति अर्थः दृष्टः। उदाहरणानि अस्य अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य वृत्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्यास्य अस्माकं क्रमे एषः 17 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।